श्रद्धया अग्निः समिध्यते श्रद्धया विन्दते हविः श्रद्धाम् भगस्य मूर्धनि वचसा वेदयामसि प्रियग्श्रद्धे ददतः प्रियग्श्रद्धे दिदासदः प्रियम् भोजेषु यद्वसु इदम् म उदितम् गृधि यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवम् भोजेषु यद्वसु अस्माकमुदितम् गृधि श्रद्धाम् देवा यजमानाः वायुगोपा उपासते श्रद्धागं हृदय्यया कूत्य श्रद्धया हूयते हविः श्रद्धाम् प्रातर्हवामहे श्रद्धा मध्यम् दिनम् परे श्रद्धागं सूर्यस्य निमृति श्रद्धे श्रद्धापयेहमा श्रद्धा देवानधिवस्ते श्रद्धा विश्वमिदम् जगत् श्रद्धाम् कामस्य मातरम् अभिषा वर्धयामसि।